श्रीसूर्यप्रातःस्मरणास्तोत्रम्। प्रातः स्मरामि खलु तत्सवितुर्वरेण्यं रूपं हि मण्डलमृचोचतनुर्जुषोंषि सामान्यस्य किरणः प्रभवादिहेतुं ब्रह्माहरात्मकमलक्ष्यमचिन्त्य रूपम्। प्रातर्नमामि तरणिं तनुवाङ्मनोभिः ब्रह्मेन्द्रपूर्वकसुरैर्नतमर्चितं च वृष्टिप्रमोचनविनिग्ररहेतुभूतं त्रैलोक्यपालनपरं त्रिगुणात्मकं च। प्रातर्भजामि सवितारमनन्तशक्तिं पापौघशत्रुभयरोगहरं परञ्च तं सर्वलोककलनात्मककालमूर्तिं गोकण्ठबन्धनविमोचनमादिदेवं। श्लोकत्रयमिदं भानुः प्रातः प्रातः पठेत्तु यः स सर्वव्याधिनिर्मुक्तः परं सुखमवाप्नुयात्। इति श्रीसूर्यप्रातःस्मरणास्तोत्रम्।